తనను ఏ ఏ పేర్లతో స్తుతించాలో, అలా స్తుతించిన వారికి తాను ఎలాంటి బాధలు కలిగించనో ఈ శ్లోకాల ద్వారా సాక్షాత్తు శనిదేవుడే స్పష్టం చేశాడు. ఈ 12 నామాలను త్రిసంధ్యలలో అంటే ఉదయం, మధ్యాహ్నం, సాయంత్రం పఠించేవారికి ఎలాంటి ఏల్నాటి శని, అష్టమ శని, శని అంతర్దశల వల్ల కలిగే పీడలు తొలగిపోతాయి. ఇది శని అనుగ్రహాన్ని త్వరగా పొందే మార్గం. శనై సరస్వధాకారీ ఛాయాభూ సూర్యనందనః మార్తండజో యమః సౌరిః పంగూశ్చ గ్రహనాయకః బ్రహ్మణ్యో క్రూరధర్మజ్ఞో నీలవర్ణో జనద్యుతిః శనై సరస్వధాకారీ ఛాయాభూ సూర్యనందనః మార్తండజో యమః సౌరిః పంగూశ్చ గ్రహనాయకః బ్రహ్మణ్యో క్రూరధర్మజ్ఞో నీలవర్ణో జనద్యుతిః శనై సరస్వధాకారీ ఛాయాభూ సూర్యనందనః మార్తండజో యమః సౌరిః పంగూశ్చ గ్రహనాయకః బ్రహ్మణ్యో క్రూరధర్మజ్ఞో నీలవర్ణో జనద్యుతిః శనై సరస్వధాకారీ ఛాయాభూ సూర్యనందనః మార్తండజో యమః సౌరిః పంగూశ్చ గ్రహనాయకః బ్రహ్మణ్యో క్రూరధర్మజ్ఞో నీలవర్ణో జనద్యుతిః శనై సరస్వధాకారీ ఛాయాభూ సూర్యనందనః మార్తండజో యమః సౌరిః పంగూశ్చ గ్రహనాయకః బ్రహ్మణ్యో క్రూరధర్మజ్ఞో నీలవర్ణో జనద్యుతిః శనై సరస్వధాకారీ ఛాయాభూ సూర్యనందనః మార్తండజో యమః సౌరిః పంగూశ్చ గ్రహనాయకః బ్రహ్మణ్యో క్రూరధర్మజ్ఞో నీలవర్ణో జనద్యుతిః శనై సరస్వధాకారీ ఛాయాభూ సూర్యనందనః మార్తండజో యమః సౌరిః పంగూశ్చ గ్రహనాయకః బ్రహ్మణ్యో క్రూరధర్మజ్ఞో నీలవర్ణో జనద్యుతిః శనై సరస్వధాకారీ ఛాయాభూ సూర్యనందనః మార్తండజో యమః సౌరిః పంగూశ్చ గ్రహనాయకః బ్రహ్మణ్యో క్రూరధర్మజ్ఞో నీలవర్ణో జనద్యుతిః శనై సరస్వధాకారీ ఛాయాభూ సూర్యనందనః మార్తండజో యమః సౌరిః పంగూశ్చ గ్రహనాయకః బ్రహ్మణ్యో క్రూరధర్మజ్ఞో నీలవర్ణో జనద్యుతిః శనై సరస్వధాకారీ ఛాయాభూ సూర్యనందనః మార్తండజో యమః సౌరిః పంగూశ్చ గ్రహనాయకః బ్రహ్మణ్యో క్రూరధర్మజ్ఞో నీలవర్ణో జనద్యుతిః శనై సరస్వధాకారీ ఛాయాభూ సూర్యనందనః మార్తండజో యమః సౌరిః పంగూశ్చ గ్రహనాయకః బ్రహ్మణ్యో క్రూరధర్మజ్ఞో నీలవర్ణో జనద్యుతిః శనై సరస్వధాకారీ ఛాయాభూ సూర్యనందనః మార్తండజో యమః సౌరిః పంగూశ్చ గ్రహనాయకః బ్రహ్మణ్యో క్రూరధర్మజ్ఞో నీలవర్ణో జనద్యుతిః
सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः
पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो
नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः
मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो
नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः
मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः सेनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो
नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः शनैः सरस्वधाकारी छायाभूः सूर्यनन्दनः
మార్తండజో యమः సౌరిः పంగూశ్చ గ్రహనాయకः బ్రహ్మణ్యో క్రూరధర్మజ్ఞో నీలవర్ణోऽంజనద్యుతిः శనైः సరస్వధాకారీ ఛాయాభూः సూర్యనందనः మార్తండజో యమः సౌరిः పంగూశ్చ గ్రహనాయకः బ్రహ్మణ్యో క్రూరధర్మజ్ఞో నీలవర్ణోऽంజనద్యుతిः ద్వాదశైతాని నామాని త్రిసంధ్యం యః పఠేన్నరః తస్య పీడాం న చైవాహం కరిష్యామి న సంశయః గోచారే జన్మలగ్నే చ వాపస్వంతర్దశాసు చ ఇతి శ్రీశనైశ్చరద్వాదశనామ స్తోత్రం.